वन्दे संस्कृतमातरं सर्वेभ्यः सुप्रभातं स्वस्ति श्रीप्लवनामसंवत्सरस्य मार्गशीर्षबहुल एकादश्याः गुरुवासरस्य तदनु एकविंशत्युत्तरद्विसहस्रतमवर्षस्य डिसेम्बर् त्रिंशत्तमदिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम् इयं संस्कृतभारती तेलङ्गाणा सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका श्रीमती रजनीप्रिया वार्तासम्पादकः सामलमोहनः अद्यतनवार्ताः प्रपञ्चस्य प्रमुखा आपिल् इङ्क् संस्था स्वीयसंस्थायां ये उत्तमतया कार्यं कुर्वन्ति तान् चित्वा तेभ्यः उद्योगिभ्यः अधिलाभांशं प्रदातुं ह्यः निर्णयं स्वीकृतवती एकैकस्मै उत्तमोद्योगिने पञ्चत्रिंशत् लक्षाधिक एककोटिरूप्यकाणि प्रदास्यति इति भारतस्य राजधान्यां देहल्यां ओमिक्रान् करोना कीटाणोः व्याप्तेः अवसरे नगरे विद्यमानानां चलचित्रमन्दिराणां व्यायामशालानां सर्वविधपाठशालानां कलाशालानां च पिधानं कर्तुं राज्यसर्वकारः ह्यः निर्णयं स्वीकृतवान् तथैव रात्रिनिर्बन्धः प्रतिदिनं रात्रौ दशवादनात् ం ప్రచలెట్రోల్ డీజిల్ ఇంధనయో మూల్యవర్ధన సామాన్య ప్రజా అతీవ కష్టం అనుభవంతో సార్ ఇవ్ విచిత ఝాార్ఖండ్ రాజ్య ముఖ్యమంత్రి శ్రీమాన్ హేమంత సోరేన్ మహోదయ ఆగామి జనవరి మాసవింశతితమ దినంకాత్ लीटर् पेट्रोल् इन्धनस्य मूल्ये पञ्चविंशतिरूप्यकाणि न्यूनीकर्तुं ह्यः निर्णयं स्वीकृतवान् किन्तु एषः अवकाशः केवलं द्विचक्रिकाचालकेभ्यः द्वैकचालकेभ्यश्च एव भविष्यति इति मध्यप्रदेशस्य सर्वकारः ह्यः पञ्चदशसर्वकारीयानां सेवकचालक द्वारपालकोद्योगानां विज्ञापनं कृतवान् आसीत् एतस्मिन् अवसरे केवलं पञ्चदश सर्वकारीयोद्योगानां निमित्तम् इञ्जिनियरिङ्ग् समापिताः एम् बि ए समापिताः पी जी समापिताः च एतावता एकादशसहस्रछात्राः आवेदनं कृतवन्तः इति मध्यप्रदेशस्य जबलपुर जनपदाधीशः श्रीमान् करमवीर शर्मा महोदयः प्रजासमस्यानां परिष्कारविषये शतदिनानि यावत् आलस्यम् अभवत् इत्यनेन कारणेन स्वस्य डिसेम्बर् मासस्य वेतनं माददतु इति अधिकारिभ्यः संसूच्य स्वस्य दण्डनं स्वयमेव कृतवान् इति तेलङ्गाणायाः ऐ ऐ टि हैद्राबाद् विश्वविद्यालये विद्यमानेभ्यः छात्रेभ्यः भारतस्य प्राचीनविज्ञानं बोधयितुं संस्कृतभाषाशिक्षणं प्रचलति अस्मिन् विषये ऐ ऐ टि हैद्राबाद् निर्देशकः श्रीमान् बी एस् महोदयः ह्यः भाषणं कुर्वन् इदानीम् अस्माकं विश्वविद्यालये शताधिकाः संस्कृतस्य अध्ययनं कुर्वन्ति अग्रे अस्माकं विश्वविद्यालये संस्कृतभाषायां विद्यमानानां प्राचीनवैज्ञानिकग्रन्थानां परिशोधनम् अपि प्रचलिष्यति इत्येवम् उक्तवान् आसीत् इति वार्ताः अद्यतनं सुभाषितम् नैव सर्वदा औषधं युक्तमस्थाने गरलं ननुजायते भावः औषधम् उत्तमं चेदपि अस्थाने विनियोगेन तत् यथा विषं भवति तथा एव सत्यवचनमपि अस्थाने वदामः चेत् तत् कदाचित् विपरीतं भवेत् अतः पुण्यकामिनः सत्यं चेदपि सर्वदा तस्य विषये शून्यवचनानि न वदेयुः इति अस्तु श्वः प्रभाते सह पुनर्मेलिष्यामः तावत्पर्यन्तं मङ्गलं भवतु धन्यवादाः मुनिजनवाणी कविजनवाणी बुधजनवाणी संस्कृतम्